ओम मुनित्रयं नमस्कृत्य चतुर्थीः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। वयं तत्पुरुषसमासप्रकरणे अग्रे पठामः। तत्र गतपाठे अस्माभिः एतावता किं किं पठितं तत् सकृत् स्मरामः। तत्र एकादिश्चैकस्य चादुक् इति सूत्रं पठितं। सूत्रस्य एकान्नविंशतिः इति उदाहरणं भवति, तत्साधितं। ततः परं वार्तिकं पठितं। वार्तिकम् इत्थम् अस्ति: षष उत्वं दत्तृदशधा सूत्रपदादेष्टुत्वं च धासु वेति वाच्यम् इति क्रमशः षोडश षड्धा षोढा कैयटमते च षड्ढा इति उदाहरणानि दृष्टानि। ततः परं परवल्लिङ्गं द्वन्द्वतत्पुरुषयोः इति सूत्रं पठितम्। तत्र मयूरकुक्कुट्यौ कुक्कुटमयूर्यौ मयूरीकुक्कुट्यौ एवं द्वन्द्वपक्षे उदाहरणम्, अर्धविप्पलिति तत्पुरुषपक्षे उदाहरणं दृष्टम्। ततः परं परवल्लिङ्गतायाः अपवादवार्तिकम् आरब्धं वर्तते। तच्च एवं: द्विगुप्राप्तापन्नालं गतिपूर्वसमासेषु प्रतिषेधो वाच्यः। नाम परवल्लिङ्गतायाः प्रतिषेधः एषु एषु विषयेषु वक्तव्यः इत्यर्थः भवतु। तर्हि अस्य वार्तिकस्य पदच्छेदः, अर्थः अस्माभिः चिन्तितः। अधुना क्रमशः उदाहरणानि द्रष्टव्यानि सन्ति। तत्र प्रथमम् उदाहरणमुच्यते: पञ्चसु कपालेषु संस्कृतः पञ्चकपालः पुरोडाशः इति। नाम सः अयं पुरोडाशः तादृशः वर्तते यः पञ्चसु कपालेषु संस्कृतः वर्तते इति। तत्र पञ्चन सुप् कपालसुप् इति भवति। ततः पञ्चसु कपालेषु संस्कृतः इत्यस्मिन् अर्थे पञ्चकपाल इति सूत्रात् संस्कृतं भक्षाः इत्यनेन अण इति प्रत्ययः अपि भवति। एवं किल? अतः तत्र तद्धितार्थोत्तरपदसमाहारे च इत्यनेन सूत्रेण समासः भवति। तद्धितार्थे गम्यमाने, यथा तद्धितार्थः अत्र अण् इति विधीयते इति। संस्कृतं भक्षाः इत्यनेन तत्र प्रत्ययः भवति, परन्तु तस्य प्रत्ययस्य प्रकृते द्विगोर्लुगनप्रत्यय इत्यनेन लुक् भवति। ततः पञ्चकपाल इत्येव अवशिष्यते। तर्हि पञ्चकपाल इति अवस्थायां पञ्चकपाल इति पदस्य किं लिङ्गं स्यात् चेत् तत्पुरुषः खलु अत्र तद्धितार्थोत्तरपदसमाहारे च इत्यनेन तत्पुरुषः अत्र विधीयते इति कृत्वा तत्र परवल्लिङ्गं द्वन्द्वतत्पुरुषयोः इत्यनेन सूत्रेण परवल्लिङ्गता प्राप्यते। नाम पञ्चकपाल, तत्र कपाल इति शब्दः नपुंसकलिङ्गे भवति। अतः नपुंसकलिङ्गत्वात् तत्र पञ्चकपालम् इति स्यात्, परन्तु तथा न भवति। कुतः?
अनेन वार्तिकेन तत्र निषेधः कृतः। किं द्विगुप्राप्तापन्नालं पूर्वगतिसमासेषु प्रकृते द्विगुसमासः वर्तते। कुतः संख्यापूर्वत्वम् अस्ति, पञ्च इति अस्ति तत्र, अतः संख्यापूर्वत्वात् द्विगुसमासः वर्तते। अतः द्विगुसमासे गम्यमाने प्रकृते पर्वलिङ्गं द्वन्द्वतत्पुरुषयोः इत्यनेन यन्नपुंसकत्वं प्राप्तं तस्य निषेधः क्रियते। कथयति अग्रे, किन्तु विशेष्यलिङ्गमेव, कपालित्यस्य लिङ्गं न भवति परन्तु विशेष्यस्य लिङ्गं भवति इत्यर्थः। अतः पंचकपाल विशेष्यपदं किं वर्तते? पुरोडाशः। स च कस्मिन् लिङ्गे वर्तते? सः पुल्लिङ्गे वर्तते। अतः पंचकपालः इत्यस्यापि लिङ्गं, पंचकपाल इति शब्दादपि पुल्लिङ्गः एव भवति। पंचकपाल इति शब्दस्य लिङ्गमपि पुल्लिङ्गम् एव भवति। अतः पंचकपालः इत्युच्यते। इति द्विगुसमासे पर्वलिङ्गतायाः निषेधस्य उदाहरणम्। अग्रे तत्र प्राप्त इति शब्दः पठितः। नाम किमुक्तं? प्राप्तापन्नालं पूर्व इति। अपि च गतिसमासेषु, नाम प्राप्त, आपन्न, अलम् एते पूर्वं वर्तन्ते, नाम पूर्वपदत्वेन सन्ति। यस्मिन् तत्पुरुषे, तादृश तत्पुरुषे अपि पर्वलिङ्गतायाः निषेधः ज्ञातव्यः इत्यर्थः। इति वार्तिकस्य अर्थः अस्माभिः कृतः आसीत्। अतः इदानीं प्राप्तशब्दः यदा पूर्वं भवति यस्मिन् तत्पुरुषसमासे, तस्यापि तत्र पर्वलिङ्गतायाः निषेधः वक्तव्यः। उदाहरणमस्ति प्राप्तजीविकः इति उदाहरणमस्ति। कथयति, अत्र उत्तरपदस्य जीविकाशब्दस्य यल्लिङ्गं तत्समासस्य न भवति इति। तत्र प्राप्तजीविकः इत्यत्र कथं विग्रहः कर्तव्यः चेत्, प्राप्तः जीविकाम् एवं रीत्या विग्रहः भवति। प्राप्तसु जीविका अम् सूत्रम् अस्माभिः पठितमासीत्, प्राप्तापन्ने च द्वितीयया इति। अतः तेन प्रकृते समासः भवति, स च तत्पुरुषसमासः वर्तते। तत्र प्राप्तजीविका इति लभ्यते सुब्लुक् इत्यादि विधाय। प्राप्तजीविका इत्यवस्थायाम् अयं तत्पुरुषः खलु प्राप्तपूर्वपदत्वमपि वर्तते। तत्र आदौ पर्वलिङ्गं द्वन्द्वतत्पुरुषयोः इत्यनेन सूत्रेण पर्वलिङ्गता प्राप्ता। पर्वलिङ्गता प्राप्ता चेत् प्राप्तः जीविकाम् इत्यस्य प्राप्तजीविका इति उदाहरणं स्यात्। नाम इति स्त्रीलिङ्गत्वं स्यात्, समस्तपदस्यापि स्त्रीलिङ्गत्वं स्यात्। तत्तु नापेक्षितम्। अतः किमुक्तं? प्राप्तपूर्वकः यः तत्पुरुषः, प्राप्त इति शब्दपूर्वकः यः तत्पुरुषः, तस्या तत्र पर्वलिङ्गतायाः निषेधः भवति। अपि च तत्र यः जीविकां प्राप्तवान् तस्य यल्लिङ्गं वर्तते तदेव लिङ्गं समस्तपदस्यापि भवति इति। अतः प्रकृते प्राप्तः जीविकां यः प्राप्तवान् अस्ति सः कश्चन पुमान् अस्ति। अतः समस्तपदस्य पुल्लिङ्गत्वं भवति। अतः प्रकृते स्त्रीलिङ्गं प्रबाध्य पुल्लिङ्गत्वं भवति इति अर्थः। तदेव कथितवान् अग्रे, अत्र उत्तरपदस्य जीविकाशब्दस्य यल्लिङ्गं तत्समासस्य न भवति। अतः समस्तपदस्य तत्र प्राप्तजीविकः यः जनः वर्तते विशेष्यरूपः,
तस्य यल्लिङ्गं तदेव लिङ्गं समस्तपदस्य अस्यापि भवति प्राप्तजीविकः देवदत्तः अथवा यः कोऽपि। अतः तत्र एवं रीत्या वार्तिकेन पर्वलिङ्गतायाः बाधः अवगन्तव्यः। अग्रे किमुक्तम्? अलं पूर्वस्य इति। अलं पूर्वस्य उदाहरणं किम्? अलं पूर्वस्य उदाहरति किम्? अलङ्कुमार्यै अलङ्कुमारिः इति। तत्र परन्तु ततः पूर्वम् अन्यः अपि शब्दः खलु मूले पठितः अस्ति। कः? नाम वार्तिके पठितः अस्ति। कः? आपन्न इति। तस्यापि उदाहरणम् एवमेव अवगन्तव्यं यथा प्राप्तजीविकः इति साधितः। तत्र आपन्नः जीविकां प्राप्तापन्ने तृतीयया इत्यनेन समासः। अन्यत् सर्वम् अपि विचारं यथा वयं प्राप्तजीविकः इत्यत्र कृतवन्तः तद्वत् सर्वोऽपि विचारः आपन्नजीविकः इत्यत्रापि भवति। तत्रापि पर्वलिङ्गतायाः प्राप्तिः दर्शनीया। ततः एतेन निषेधः वक्तव्यः, वार्तिकेन निषेधः वक्तव्यः। अतः आपन्नजीविकः इत्येव उदाहरणं भवति। तत्र विशेषः नास्ति। प्राप्तजीविकः इति वदेव सोऽपि समासः भवति इति कृत्वा एषः तत्र पृथक्तया न व्याख्यातवान्, व्याख्याता मूले इत्यर्थः। अलं पूर्वस्य उदाहरति इदानीं किम्? अलङ्कुमार्यै अलङ्कुमारिः इति। तत्र कथयति अत्र उत्तरपदकुमारीलिङ्गं समासस्य न भवति इति। कुमार्यै अलं कश्चन पुरुषः वा अथवा कश्चन कुमारः वा इत्यर्थः। अलं कुमार्यै इति अवस्थायाम् अलं कुमारी ङे तत्र अलम् इति पर्याप्त्यर्थे स्वीकर्तुं शक्यते, अव्ययं तद्। अतः प्रकृते समासः भवति। समासानन्तरं सुब्लुक् प्रातिसंज्ञा अलङ्कुमारी इति लभ्यते। तत्र अलङ्कुमारी इत्यवस्थायां कुमारी यः शब्दः अस्ति सः एकविभक्तिकत्वं प्राप्नोति। नाम नित्यविभक्तिकत्वं तस्य वर्तते। अतः एकविभक्तिजा पूर्वनिपाते इत्यनेन सूत्रेण तस्य उपसर्जनसंज्ञा भवति। उपसर्जनसंज्ञायां गोस्त्रियोरुपसर्जनस्य इत्यनेन तस्य ह्रस्वत्वमपि भवति। अतः अलङ्कुमारि इति प्रयोगः भवति। ततः सुप्रत्ययः सुस्थाने विसर्गः अलङ्कुमारिः इति सिद्ध्यति। अलङ्कुमारिः नाम कश्चन जनः। तर्हि तत्रापि कुमारी शब्दः प्रकृते तत्पुरुषः अस्ति। तत्पुरुषः सति कुमारी शब्दः परशब्दः वर्तते। परशब्दः स च स्त्रीलिङ्गे भवति। स्त्रीलिङ्गे भवति इति कृत्वा पर्वलिङ्गता प्राप्ता। पर्वलिङ्गं द्वन्द्व तत्पुरुषयोः इत्यनेन सूत्रेण, परन्तु सा नापेक्षिता अत्र। अतः सूत्रे द्विप्राप्तापन्नालं पूर्व इत्यनेन वार्तिकेन निषेधः कृतः। अतः यः कुमार्यै अलम् अस्ति देवदत्तादिः तस्य पुल्लिङ्गस्य एव लिङ्गम् अत्र भवति अलङ्कुमारिः इति। अत्र कश्चन विचारः। उदाहरणं तु साधितं, परन्तु उदाहरणसिद्धिः यदा अस्माभिः उक्ता तदा तत्र समासविधायकं सूत्रं न उक्तम्। समासः केन सूत्रेण प्रकृते स्यात् इत्यादि शङ्कायाः समाधानम् इदानीम् अग्रे अस्माभिः कर्तव्यम् अस्ति। किं कथयति? नन्वत्र तदर्थादियोगाभावात् न चतुर्थी समासः इति। अलं कुमार्यै तत्र यथा यूपायदारु इति खलु कथयामः। यूपदारुः इति तत्र तु चतुर्थी तदर्थार्थबलिहितसुखरक्षितैः इत्यनेन समासः भवति, परन्तु चतुर्थ्यन्तस्य तत्र पूर्वनिपातोऽपि भवति इत्यपि स्मर्तव्यम्। प्रकृते तु
चतुर्थ्यन्तं कुमार्यै इति अस्ति, तस्य तु पूर्वनिपातः नापेक्षितः। अलङ्कुमारिः इत्यत्र कुमारी शब्दस्य उत्तरपदत्वेन श्रवणात्। किञ्च एवमपि समासः न सम्भवति। कुतः? तदर्थादियोगाभावात्। चतुर्थी तदर्थार्थबलिहितु सुखरक्षितैः एतेषां योगः नास्ति अत्र। तस्य सूत्रस्य प्रकृतिप्रवृत्तिरेव नास्ति। अतः प्रकृते तेन समासः भवितुं नार्हति। न च चतुर्थी इति योगविभागात् समासः अत्र कर्तव्यः। यथा अस्माभिः पूर्वं तत्र एकेन नविंशतिः इत्यत्र तृतीयार्थेन तृतीया इति योगविभागं विधाय समासः कृतः। तद्वत् अत्रापि समासः कर्तुं न शक्यते। कुतः? तथा चेत् चतुर्थ्यन्तस्य चतुर्थी इति प्रथमान्तनिर्दिष्टत्वात् पूर्वनिपातः स्यात्। तथा चेत् कुमारी इत्यस्य पूर्वनिपातः स्यात्, तत्तु नापेक्षितम्। अतः तत्र काचित् युक्तिः दर्श्यते, परन्तु अन्यः अपि एकः विधिः अस्ति समासस्य, चतुर्थी समासः, सोऽपि अत्र न प्राप्नोति। कथं? पश्यतु, किं कथयति? पर्यादयो ग्लानाद्यर्थे चतुर्थ्या इत्यपि न सम्भवति। तस्य समासस्य नित्यत्वेन अलङ्कुमार्यै इति भाष्ये विग्रह प्रदर्शन अनुपपत्तेः तदपि न भवति। कुतः? पर्यादिषु अलम् इति अन्तर्भाव्य ग्लानाद्यर्थे, तत्र ग्लानाद्यर्थे पर्याप्त्यर्थं च अन्तर्भाव्य तेन वा समासः खलु अत्र कर्तुं शक्यते। क्व अलङ्कुमार्यै इत्यत्र? परन्तु न, सोऽपि समासः अत्र न भवति। कुतः? यतः स तु समासः नित्यसमासः अस्ति। नित्यसमासत्वेन प्रवृत्तिम् अर्हति सः समासः। तत्र नित्यसमासश्चेत् पक्षे वाक्यं न भवति। तर्हि अलङ्कुमार्यै इत्यत्र नित्यसमासः न इत्यत्र किं विनिगमकम् इति चेत् ऋषिवचनं विनिगमकं भवति। तद् ऋषिवचनं पतञ्जलि ऋषिवचनं। किं कथयति? अलङ्कुमार्यै इति भाष्ये विग्रह प्रदर्शन अनुपपत्ते, नाम भाष्ये अलङ्कुमार्यै एवं रीत्या विग्रहः दर्शितः। कस्य? अलङ्कुमारिः इति प्रयोगस्य। एवं तर्हि यदि अलङ्कुमार्यै इत्यत्र नित्यसमासः यदि स्यात् तर्हि तस्य विग्रहकथनं न युज्येत। अलङ्कुमार्यै इति विभज्य विग्रहकथनमपि न स्यात्। यतः तत्तु नाम लौकिकविग्रहः नाम वाक्यत्वेन कथनं। तर्हि नित्यसमासत्वं यदि स्यात् अथवा पर्यादयो क्रानाद्यर्थे इत्यनेन एव यदि अत्र समासः स्यात् तर्हि तु विग्रहकथनं न युज्येत। यच्च भाष्यकारेण स्वयम् अलङ्कुमार्यै इति पृथक् कृत्य विग्रहः दर्शितः अस्ति। असमासावस्थापन्नः विग्रहः दर्शितः अस्ति, लौकिकविग्रहः अलङ्कुमार्यै। तर्हि तदपि न युज्येत। अतः नायन् नित्यसमासः। नित्यसमासः न इति चेत् नित्यसमासः न इति कृत्वा पर्यादयो ग्लानाद्यर्थे इत्यनेन तत्र समासः अपि न वक्तुं शक्यते। यतः तेन तु नित्यसमासः भवति। अस्तु, तर्हि किं भोः? चतुर्थी योगविभागेनापि समासः न भवति। कुतः? चतुर्थ्यन्तस्य प्रकृतिकुमार्यै इत्यस्य पूर्वनिपातापत्तेः। किञ्च पर्यादयो ग्लानाद्यर्थे इत्यनेनापि समासः न भवति। कुतः? तेन नित्यतया समासविधानात्। तर्हि कथम् अत्र समासः वक्तव्यः? तत्र कथयति किम्? अत एव इति मूले उक्तम्। अत एव ज्ञापकात् समासः। अतएव ज्ञापकात् समासः भवति वा? नाम कस्मात् ज्ञापकात्? नाम प्रकृते अलम् शब्दपाठः यः कृतः तदलम् शब्दपाठ सामर्थ्यादेव ज्ञायते यत् अलम् कुमार्यै
अत्र अलम् इत्यस्य कुमार्यै इत्यनेन अनित्यसमासः भवति, नाम वाक्यमपि भवति समासोऽपि भवति। अतः अत्र अलङ्ग्रहण ज्ञापकेन एव इदं ज्ञायते। किमुक्तम्? अलं पूर्वगतिसमासेषु, नाम द्विगुसमासे, प्राप्तपूर्वपदे तत्पुरुषसमासे, आपन्नपूर्वपदे तत्पुरुषसमासे, अलं पूर्वपदे तत्पुरुषसमासे च। तर्हि यदि अत्र समासः न विवक्षितः स्यात् अथवा प्रकृते अलम् इत्यस्य कुमार्ये इत्यनेन सह अनित्यसमासः यदि न भवितुम् अर्हेत्, तर्हि वार्तिककारः अत्र अलं पूर्व इति ग्रहणमेव न कुर्यात्। अतः प्रकृते समासं वक्तुं न किमपि सूत्रं वर्तते, न च किमपि वार्तिकं वर्तते, परन्तु एतत् वार्तिके अलम् पूर्वग्रहणम् एव ज्ञापकं वर्तते अलम् इत्यस्य कुमार्ये इत्यनेन सह समासाय। अतः क्वचित् ज्ञापकवशादपि कार्याणि क्रियन्ते। प्रकृते अपि अयं समासः ज्ञापकात् समासः भवति। तच्च ज्ञापकम् अलम् पूर्वम् इति, नाम अलम् पूर्व इति वचनेन ज्ञायते। पुनः अग्रे उक्तं समासेषु इत्यपि उक्तं। तर्हि नाम अलम् पूर्वं यस्मिन् समासे भवति तत् निश्चयेन तत्र कश्चन समासः विवक्षितः। तत्र च उदाहरणमपि प्रसिद्धम् अस्ति एव, अलङ्कुमार्यै, अलङ्कुमारिः इति। अतः तत्र समासः अनेन ज्ञापकेन एव वक्तव्यः। नास्ति तत्र किमपि सूत्रं, नास्ति तत्र च किमपि वार्तिकं, ज्ञापकेन एव समासः भवति इत्यर्थः। अग्रे कथयति, एकविभक्तिजा पूर्वनिपाते इति कुमारी शब्दस्य उपसर्जनत्वात् ह्रस्वः। तस्मिन् विषये तु उक्तमेव, नाम अलङ्कुमारिः इति कथं सिद्धम् इति पूर्वम् अस्माभिः उक्तमेव, यत् तस्य नियतविभक्तिकत्वात् उपसर्जनत्वात् गोस्त्रियोरुपसर्जनस्य इत्यनेन ह्रस्वः भवति इत्यर्थः। एवञ्च अलम् पूर्वस्यापि तर्हि अत्र मुख्यः विषयः तु अस्माभिः चर्चितः एव पूर्वमेव, नाम कुमारी इति उत्तरपदलिङ्गता प्राप्यते समस्तपदस्यापि, परन्तु तां परवल्लिङ्गतामपि प्रबाध्य तस्याः परवल्लिङ्गतायाः प्रकृतवार्तिकेन निषेधः क्रियते। अतः यः कुमार्यै अलम् अस्ति विशेष्यरूपः तस्य एव लिङ्गम् अलङ्कुमारिः इति शब्दः गृह्णाति इत्यर्थः। भवतु अन्ते किमुक्तं? गतिसमासेषु इत्युक्तम्। गतिसमासेष्वपि परवल्लिङ्गता या अस्ति तस्याः बाधः अवगन्तव्यः। नाम गतिसमासः तत्पुरुषस्य एव एकः भेदविशेषः। अतः तत्रापि परवल्लिङ्गं द्वन्द्व तत्पुरुषयोः इत्यनेन परवल्लिङ्गता प्राप्यते, परन्तु एतेन वार्तिकेन निषेधः क्रियते। तत्र उदाह्रियते किं? निष्कौशाम्बिः। व्याख्याता किं कथयति? गतिसमासमुदाहरति निष्कौशाम्बिः इति। निष्क्रान्तः कौशम्ब्याः इति खलु विग्रहः क्रियते। तत्र च निरादयः क्रान्ताद्यर्थे पञ्चम्या इत्यनेन समासः भवति। प्रातिपदिकसंज्ञा सुब्लुक् इत्यादिकं विधाय कौशाम्बी निर् इति अवशिष्यते। निरित्यस्य विसर्गत्वं भवति, षत्वं भवति, निष्कौशाम्बी इति लभ्यते। तस्याम् अवस्थायां तत्र परवल्लिङ्गं द्वन्द्वतत्पुरुषयोः इत्यनेन कौशाम्बी शब्दलिङ्गं किं कथयति व्याख्याता? अत्र कौशाम्बी शब्दलिङ्गं समासस्य न भवति। कौशाम्बी इति शब्दस्य लिङ्गं भवति तत् समस्तपदस्य न भवति इत्यर्थः। अतः तत्र यः निष्क्रान्तः, नाम कौशाम्बी इत्याख्यया नगर्या यः निष्क्रान्तः तस्य विशेष्यरूपस्यैव निष्कौशाम्बिः इत्यस्य लिङ्गं भवति। अत्रापि एकविभक्ति च पूर्वनिपाते इत्यनेन
कौशाम्बी इत्यस्य उपसर्जनसंज्ञा भवति उपसर्जनत्वात् गोस्त्रियोरुपसर्जनस्य इत्यनेन ह्रस्वः भवति सुसस्य ऋत्वे विसर्गे सति निष्कौशाम्बिः इति रूपं सिद्धं भवति इत्यर्थः। एवं खलु। अग्रे कश्चन विचारः उपस्थाप्यते। यद्यपि निरादिसमासः एव अयं न तु गतिसमासः इति उच्यते। नाम अयं निरादिसमासः एव अस्ति, गतिसमासः नास्ति। कुतः? निर इत्यस्य गतिसंज्ञा नास्ति इति उच्यते। कुतः? क्रियायोगाभावात् इति। न तु गतिसमासः। प्रादिग्रहणम् अगत्यर्थम् इत्युक्तेः क्व तत्र कुगतिप्रादयः इति इत्यत्र प्रादिग्रहणं यत् कृतं वर्तते तद् अगत्यर्थं वर्तते। नाम यत् प्रादिनां यत्र गतिसंज्ञा न भवति तत्रापि समासः भवतु, तदर्थं प्रादिग्रहणं कृतं वर्तते इत्यर्थः। एवं खलु। प्रादिषु च तत्र चत्वारि वार्तिकानि विभक्तानि वर्तन्ते, तानि च अस्माभिः विस्तरेण पठितानि सन्ति। अतः किं कथयति? प्रादिग्रहणम् अगत्यर्थम् इत्युक्तेः। नाम प्रादिग्रहणम् अगत्यर्थं वर्तते इति पूर्वं प्रतिपादितम् अस्माभिः। तत्रैव किं कुत्र प्रादयः कुगतिप्रादयः इति समासपठनसमये। तथापि तर्हि कुतः गतिसमासेषु इत्युक्तं वार्तिके? तस्य समाधानं किं? तथापि नाम किमुच्यते? गतिसमासग्रहणं नाम प्रकृतवार्तिके गतिसमासग्रहणं प्रादिसमासोपलक्षणम् इत्याशयः। प्रकृते गतिसमासग्रहणं यद् कृतं सः प्रादिसमासोपलक्षणं नाम प्रादिसमासस्य उपलक्षणं नाम ज्ञापकम् अस्ति इत्यर्थः। अतः गतिसमासेनैव अत्र निरादिसमासः अपि ग्राह्यः। अतः निरादिसमासस्य उदाहरणे अस्मिन् निरादिसमासः नाम प्रादिसमासस्य एव कश्चन भेदविशेषः। निरादयः क्रान्ताद्यर्थे द्वितीयया पञ्चम्या इत्यनेन यः विधीयते इत्यर्थः। अतः किमुच्यते? गतिसमासग्रहणं प्रादिसमासोपलक्षणं नाम प्रकृते गतिसमासेषु इति यदुक्तं क्व वार्तिके दिगुप्राप्तापन्नालं पूर्वगतिसमासेषु तत्र तद् प्रादिसमासस्य लक्षणं नाम ज्ञापकम् अस्ति। तेन प्रादिषु अन्यतमः यः अस्ति निरादिसमासः तस्य उदाहरणं निष्कौशाम्बिः इति यद् वर्तते तस्मिन् उदाहरणे पर्वल्लिङ्गतायाः बाधः नाम पर्वल्लिङ्गं द्वन्द्वतत्पुरुषयोः इति सूत्रेण या पर्वल्लिङ्गता प्राप्यते तस्याः पर्वल्लिङ्गतायाः बाधः अनेन वार्तिकेन भवति इत्यर्थः। अन्यथा निष्कौशाम्बी इत्येव भवति स्म। एवं किल? एवं तर्हि एतावान् विचारः परवल्लिङ्गं द्वन्द्वतत्पुरुषयोः इत्यत्र पठिते वार्तिके द्विगुप्राप्तापन्नालम् इत्यत्र वर्तते। इदं च वार्तिकं पर्वल्लिङ्गतायाः एव क्षेत्रस्य सङ्कोचपरकं वार्तिकम् इति भवतु। इतः परं वयम् अग्रिमं सूत्रं पश्यामः। सूत्रं वर्तते पूर्ववदश्ववडवौ इति। तत्र प्रथमं पदं वर्तते पूर्ववत् इति। द्वितीयं पदं वर्तते अश्ववडवौ इति। तत्र पूर्ववत् इति वति प्रत्ययान्तत्वात् अव्ययत्वं भजते। पूर्वेण तुल्यं पूर्ववत् इति।
इति वा इति तत्र तस्य अर्थः ज्ञातव्यः। पूर्वेण तुल्यं पूर्ववत्। द्वितीयं पदं वर्तते अश्ववडवौ। तस्य कथं विग्रहः? अश्वश्च वडवा च अश्ववडवौ तयोः इतरेतरयोगद्वन्द्वः अश्ववडवौ इत्युच्यते। तदेव तत्र इदं यत् सूत्रं वर्तते तस्य अर्थः कः? तस्य अर्थः अस्माभिः प्रसङ्गवशात् स्वयं ज्ञातव्यः। किं? पूर्व अश्वशब्दयोः अश्ववडवशब्दयोः पूर्ववत् लिङ्गं भवति इति। एवं खलु? नाम अश्व अपि च अश्वश्च वडवा च। तत्र अश्वः पश्यन्तु पुल्लिङ्गे वर्तते, वडवा इति स्त्रीलिङ्गे वर्तते। अश्वस्य तत्र स्त्रीलिङ्गे वडवा इति प्रयोगः क्रियते। नाम अश्वः यः अस्ति पुमान् पुल्लिङ्गस्थः, तस्य स्त्रीलिङ्गे या भवति सा वडवा इत्युच्यते। तर्हि प्रकृते परवल्लिङ्गं द्वन्द्वतत्पुरुषयोः इत्यनेन सूत्रेण प्रकृते विद्यमानस्य तत्पुरुषस्य द्वन्द्वः अत्र वर्तते। क्षन्तव्यः, तत्पुरुषः न, प्रकृते विद्यमानस्य द्वन्द्वस्य परवल्लिङ्गता प्राप्ता। परवल्लिङ्गता यदि स्यात् तर्हि कुक्कुटमयूर्यौ इतिवत् अश्ववडवे इति स्यात्। परन्तु एतत् शब्दद्वये विषये तथा न। यत्र अश्वशब्देन सह वडवा इति शब्दः समस्यते द्वन्द्वे, तत्र पूर्वपदस्य यल्लिङ्गं तल्लिङ्गं समस्तपदस्य भवति। अतः इदं सूत्रमपि तत्र परवल्लिङ्गतायाः बाधकम् इति चिन्तनीयम्। पूर्ववत् नाम पूर्वशब्दः यः वर्तते अश्ववडौ इत्यनयोः अश्वशब्दः, तस्य यल्लिङ्गं तद्वत् समस्तपदस्यापि लिङ्गं भवति इति। तर्हि तत्र अश्ववडवा इत्यस्मात् औ प्रत्यये सति अश्ववडवौ इत्येव प्रयोगः भवति। विश्वपा इत्यस्य विश्वपौ इति यथा पुल्लिङ्गे सिद्ध्यति किल, तद्वद् अश्ववडवा इत्यस्यापि पुल्लिङ्गत्वमेव भवति। अतः अश्ववडवौ इति भवति, न तु अश्ववडवे इति भवति। एवं रीत्या अस्य अर्थः उदाहरणञ्च। उदाहरणं सूत्रे साक्षादेव उक्तं, तदेव च उदाहरणं भवति। व्याख्याता किं कथयति तत् पश्यामः। अश्वश्च वडवा च इति द्वन्द्वे परवल्लिङ्गं बाधित्वा पूर्वलिङ्गार्थमिदम्। एषः विषयः स्पष्टीकृत एव। अग्रे कथयति अश्ववडवौ इति द्वन्द्वः पूर्वपदस्य लिङ्गं लभते इत्यर्थे बहुवचने विभक्त्यन्तरे च न स्यात्। कश्चन विचारः अस्ति, जागरूकतया श्रोतव्यः, तदा अवगम्यते। नाम द्वन्द्वः पूर्वपदस्य लिङ्गं लभते। अश्ववडवौ इति यः द्वन्द्वः वर्तते सः पूर्वपदस्य लिङ्गं नाम अश्व इत्यस्य लिङ्गं लभते। सत्यं लभते अस्माभिः उदाहरणमपि साधितं। किम्? अश्ववडवौ इत्येव भवति, पुंलिङ्गत्वमेव भवति, अश्ववडवे इति न भवति इत्यर्थे। नाम एतादृशे अर्थे कर्तव्ये कस्य? पूर्ववदश्ववडवौ इति सूत्रस्य बहुवचने विभक्त्यन्तरे च न स्यात्। एतावती एव अर्थे कृते तस्य बहुवचनत्वं न स्यात्, द्विवचनत्वमेव स्यात्। अपि च विभक्त्यन्तरे न स्यात्, नाम अन्यस्यां विभक्तौ अपि न स्यात्। प्रथमा स्यात्, द्वितीया स्यात्, तावदेव। तत्र तृतीया न स्यात्, चतुर्थी न स्यात्, पञ्चमी न स्यात्। एवं खलु? पुनः द्विवचनमेव स्यात्, बहुवचनं न स्यात्। परन्तु अपेक्षितं बहुवचनमपि।
ध्यानेन श्रोतव्यम् अपेक्षितं बहुवचनमपि अश्ववडव इति शब्दद्वयस्य समासेन बहुवचनमपि अपेक्षितम् अपि च अन्या अपि विभक्तिः अपेक्षिता तृतीया वा चतुर्थी वा किं भोः तथा कथं भवता उच्यते इति कथ्यते तत्र नाम साक्षात् ज्ञायते खलु अश्ववडवौ इति शब्दः पठितः तत्र उक्तं पूर्ववत् नाम पूर्वशब्दस्य यल्लिङ्गं तदेव लिङ्गं समस्तपदस्यापि भवति अपि च द्विवचनान्ततया एव उदाहरणं दत्तम् अश्ववडवौ तर्हि कथं भवति अपि च तत्र पुल्लिङ्गे द्विवचनान्ततया एव उदाहरणं दत्तम् अपि च इदम् उदाहरणम् अधिकाधिकं प्रथमाविभक्तेः द्विवचने द्वितीयाविभक्तेः च द्विवचने एव अस्माभिः अवगन्तुं शक्यते तर्हि साक्षात् सूत्रे एव उदाहरणं पठितं कथं भवता उच्यते विभक्त्यन्तरे अपि रूपम् अपेक्षितम् अपि च नाम प्रथमां द्वितीयां विधाय तृतीया इत्यादिषु अपि प्रयोगः अपेक्षितः अपि च कथमुच्यते बहुवचने अपि तत्र प्रयोगः भवति इति परन्तु नैव तत्र अवधानं कर्तव्यं ऋषेः अभिप्रायः अवगन्तव्यः अत्र बहुवचने अपि प्रयोगः अपेक्षितः अपि च विभक्त्यन्तरे नाम प्रथमां द्वितीयां च विधाय अन्यासु विभक्तिषु अपि अत्र प्रयोगः अपेक्षितः कथं तच्च युक्त्या अथवा ऋषेः स्वारस्यं ऋषेः अभिप्रायं विज्ञाय एव अस्माभिः अवगन्तुं शक्यते तत्र कथयति इत्यत आह किमाह द्विवचनमतन्त्रम् द्विवचनम् अतन्त्रम् अस्ति द्विवचनम् अत्र न तन्त्रं न तन्त्रं नाम प्रधानं न तन्त्रम् अप्रधानं नाम मुख्यं नास्ति परन्तु द्विवचनम् अत्र उपलक्षणं वर्तते उपलक्षणं नाम ज्ञापकं वर्तते खलु किं कथयति अग्रे द्विवचनं विभक्तिश्च इति द्वयमपि अविवक्षितम् इत्यर्थः प्रकृतद्विवचनस्य यः प्रयोगः कृतः क्व अश्ववडवौ तस्य प्राधान्यं न भवति तेन नाम द्विवचने एव अयं प्रयोगः भवति इति न चिन्तनीयं तेन प्रकृते द्विवचनं विभक्तिः च इति द्वयमपि अविवक्षितं नाम सूत्रे द्विवचने एव प्रयोगः भवति इति न विवक्षितं सूत्रकारस्य अपि च केवला प्रथमा अथवा द्वितीया एव विभक्ति भवति प्रथमायाः द्वितीयायाः द्विवचनम् एव केवलं भवति इति न विवक्षितं वर्तते इति नाम एषा विवक्षा नास्ति सूत्रकारस्य परन्तु सूत्रकारः अत्र किं वक्तुम् इच्छति नाम अश्ववडव इति शब्दयोः सत्यं परवलिङ्गतायाः तु बाधः भवति एव परन्तु द्विवचनम् एव भवति इति न बहुवचनमपि अत्र भवति अपि च अन्या अपि विभक्तिः अत्र भवितुम् अर्हति तृतीया चतुर्थी इत्यादयः विभक्तयः अपि भवितुम् अर्हन्ति द्विवचने बहुवचने च एतेषां प्रयोगाः भवितुम् अर्हन्ति कथमिदमुच्यते इति चेत् पूर्ववद्ग्रहणम् अत्र लिङ्गम् नाम विभक्त्यन्तरे अश्ववडव अनयोः प्रयोगः अपि च वचनान्तरे बहुवचने अपि अनयोः अश्ववडव इति शब्दयोः प्रयोगः भवितुम् अर्हति इत्यत्र सूत्रे पूर्ववद् इति ग्रहणमेव लिङ्गं वर्तते कथं लिङ्गं भवति भोः तदपि प्रतिपाद्यते कुतः अन्यथा निपादनादेव सिद्धे किन्तेनेति भावः यदि सूत्रकारस्य अश्ववडवौ इत्येव प्रयोगः अपेक्षितः स्यात् तर्हि पूर्ववत् इति ग्रहणमेव किमर्थं कुर्यात् भोः एतावत् चिन्तयतु भवान् साक्षात् अश्ववडवौ इति कथयित्वा तत्र द्विवचनान्ततायाः अपि च प्रथमा द्वितीया विभक्त्यन्ततायाः एव तत्र विवक्षां संस्थाप्य
केवलम् अश्वबडवौ एतावदेव निपातनं करोति स्म। तावदेव। यदि अश्वबडवौ इत्येव तत्र नित्यद्विवचनान्तमेव अपेक्षितं यदि अभविष्यत्, अपि च प्रथमा अथवा द्वितीया विभक्तिः एव तत्र अपेक्षिता यदि अभविष्यत्, तर्हि अश्वबडवौ तावदेव वदति स्म। तेनैव लप्स्यते स्म खलु। किमर्थम् एतावत् गौरवं कृतवान् पूर्ववत् इति उक्त्वा। एवं चेत् तत्र पूर्ववत् शब्दः ज्ञापकः भवति यत् अश्वबडवौ इति तु तावत् नाम केवलम् उपलक्षणमात्रं वर्तते। नाम इदं सूत्रं नाम पूर्ववत् इति सूत्रेण तत्र पूर्ववत् सूत्रे पूर्ववत् इति ग्रहणेन ज्ञाप्यते यद् अश्वबडवौ इति तु केवलम् एकं तत्र उदाहरणत्वेन तेन प्रतिपादितम्। तेन तत्र अर्थः एवम् अवगन्तव्यः, नाम अश्वबडव इति प्रसङ्गे पूर्वशब्दः यः अश्व वर्तते तस्य यल्लिङ्गं तद् उत्तरलिङ्गस्यापि भवति। अपि च तेन पूर्ववद् ग्रहणेनैव अयमपि सिद्धान्तः तत्र आविष्कृतः भवति यत् प्रकृते बहुवचनम् अपि भवति, अपि च अन्याः विभक्तयः अपि भवन्ति। अतः एव मूले एतम् आशयम् एव मनसि संस्थाप्य मूले उक्तवान्। पश्यन्तु, अश्वबडवौ, पुनः बहुवचने अपि उक्तवान् अश्वबडवान्, पुनः तृतीया विभक्तेः बहुवचने अपि उक्तवान् अश्वबडवैः। एवमेव अग्रेपि प्रयोगाः अस्माभिः अश्वबडवाभ्याम्, अश्वबडवेभ्यः, अश्वबडवाभ्याम्, अश्वबडवेभ्यः, अश्वबडवयोः, अश्वबडवानाम्, अश्वबडवयोः, अश्वबडवेषु, विश्वपासु इति भवति पुल्लिङ्गे अश्वबडवासु। एवम् अन्येपि प्रयोगाः ज्ञातव्याः इत्यर्थः। बहुत्वे तु तत्र विग्रहः अश्वश्च बडवा च इति न भविष्यति। बहुत्वे बहुवचनत्वेनैव विग्रहः भविष्यति। अश्वाश्च बडवाश्च इति वा अश्वश्च बडवाश्च इति वा खलु, अथवा अश्वाश्च बडवा च इति वा विग्रहः बहुवचनविवक्षायां भविष्यति। अतः पूर्ववत् इति शब्दग्रहणसामर्थ्यात् इदं सर्वम् अपि प्रपञ्चं स्फुटीभवति। अतः अत्र सूत्रकारस्य तात्पर्यम् अस्ति इत्यर्थः। एवञ्च एतावान् विषयः पूर्ववदश्वबडवौ इति सूत्रे भवति। तस्य च अस्माभिः अत्र विचारणा कृता। अधुना वयम् अग्रिमं सूत्रं प्रविशामः। अग्रिमं सूत्रं भवति रात्रान् हाहाः पुंसि इति। पश्यन्तु, तत्र पूर्ववदश्वबडवौ इति सूत्रं द्वितीयाध्यायस्य चतुर्थपादस्य 27 सूत्रं भवति। तदनन्तरं हेमन्तशिशिरावहोरात्रे चच्छन्दसि इति 28 सूत्रं भवति। तदनन्तरं वर्तते अष्टाध्याय्याः क्रमे रात्रान् हाहाः पुंसि इति। रात्रान् हाहाः पुंसि इति सूत्रे द्वे पदे स्तः। प्रथमं पदं किं? रात्रान् हाहाः इति। तस्य कथं विग्रहः इति चेत् रात्रश्च अह्नश्च अहश्च रात्रान् हाहाः इतरेतर योगद्वन्द्वः भवति। एवं खलु। तदनन्तरं पुंसि इति सप्तमी विभक्तेः एकवचनं भवति। पुंस इति शब्दस्य अत्र तदेव
सूत्रेव सूत्रार्थः सन्निहितः वर्तते। कथयति, किं कथयति? एतदन्तौ द्वन्द्वतत्पुरुषौ पुंस्येव। तत्र इदमस्ति खलु, अस्माकं पर्वल्लिङ्गं द्वन्द्वतत्पुरुषयोः, ततः द्वन्द्वतत्पुरुषयोः अनुवर्तनमत्र भवति। अतः सूत्रार्थः क्रियते एतदन्तौ। एतत् शब्देन तत्र रात्रान् हा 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 ग्राह्यः। नाम रात्रशब्दः यस्य द्वन्द्वस्य अन्ते भवति अथवा तत्पुरुषस्य अन्ते भवति, अपि च अह्नशब्दः यस्य द्वन्द्वस्य अन्ते भवति अथवा तत्पुरुषस्य अन्ते भवति, अपि च अहन् इति शब्दः यस्य द्वन्द्वस्य अन्ते भवति अथवा तत्पुरुषस्य अन्ते भवति। तत्र तादृश रात्रान्तः शब्दः अथवा अह्नान्तः शब्दः अथवा अहन्नन्तः शब्दः पुंसि एव, पुल्लिङ्गे एव भवति इति। अयमपि शब्दः पर्वल्लिङ्गतायाः अपवादः। इदमपि सूत्रं पर्वल्लिङ्गतायाः अपवादसूत्रं भवति। उदाहरणानि तु क्रमशः वयं पठिष्यामः। व्याख्याता कथम् आरभते इति पश्यामः। किं कथयति? द्वन्द्वतत्पुरुषयोः इत्यनुवृत्तं प्रथमा बहुवचनान्तेन विपरिणतं रात्रिभिः विशेष्यते, अतः तदन्तविधिः भवति। अत एव एतादृशः अर्थः लभ्यते। कीदृशः? एतदन्तौ इति। अस्तु, अग्रे कथयति रात्रान्हाहान्त द्वन्द्वतत्पुरुषाः पुंसि इत्यर्थः। नाम एते पुल्लिङ्गे एव भवन्ति इति अर्थः वर्तते। एवं खलु? तत्रोच्यते उदाहरणानि फलितमाः। नाम ततः पूर्वं सूत्रार्थविषये चर्चां कुर्वन् अस्ति कः? व्याख्याता। फलितमाः एतदन्तौ इति सः सूत्रार्थः अस्माभिः दृष्टः एव। पर्वल्लिङ्गतापवादः इत्यपि उक्तम्। अग्रे कश्चन विचारः अत्र अस्ति। उदाहरणानि तु पश्चात् अवलोकयिष्यन्ते। आदौ विचारः कश्चन अस्ति प्रकृते। किं कथयति? ननु अहोरात्र इति समाहारद्वन्द्वे अहश्च रात्रिश्च इति खलु सनपुंसकम् इति नपुंसकत्वप्रसङ्गः। कुतः? समाहारः नपुंसकलिङ्गे भवति खलु। अतः सनपुंसकमिति पठिष्यमाणं सूत्रम् अचिरेणैव पठिष्यते। अग्रिमं सूत्रं तदेव अस्ति। किं? सनपुंसकम् इति। अतः तेन सूत्रेण प्रकृते नपुंसकत्वं प्राप्नोति। नपुंसकत्वप्रसङ्गः। अग्रे कथयति न च नपुंसकत्वस्य अपि अयं पुंस्त्वविधिः अपवादः इति वाच्यम्। नाम नपुंसकत्वस्य कस्य? सनपुंसकम् इति। अग्रिमं सूत्रं सनपुंसकम् इति नास्ति, क्षन्तव्यः। अग्रिमं सूत्रं तु अपथन् नपुंसकम् अस्ति। परन्तु अचिरेण एव अस्मिन्नेव प्रकरणे सनपुंसकम् इत्यपि पठिष्यते। पञ्चषाणि सूत्राणि पठित्वा अग्रे भवतु। तथापि किं कथयति? न च नपुंसकत्वस्य अपि अयं पुंस्त्वविधिः अपवादः। नपुंसकत्वस्य कस्य? सनपुंसकत्वम् इत्यस्य 17 तत्सूत्रं भवति।
द्वितीयाध्यायस्य चतुर्थपादस्य सप्तदशं सूत्रम् अस्ति किं सनपुंसकं तद्बुद्धौ सम्यक् स्थापनीयम् एवं खलु तस्यापि अयम् अपवादः कः अपवादः रात्रान्हाः पुंसि इति न वक्तव्यम् इति कथयति एषः कुतः तत्र कारणं दर्शयति पुरस्तात् अपवादाः अनन्तरान् विधीन् बाधन्ते नोत्तरान् इति न्यायेन अस्य पुंस्त्वविधेः कः पुंस्त्वविधिः रात्रान्हाः पुंसि च रात्रान्हाः पुंसि इति पुंस्त्वविधेः परवल्लिङ्गता मात्रापवादत्वात् नाम परवल्लिङ्गतायाः एव अपवादत्वं वर्तते इत्यर्थः अग्रे कथयति तस्मात् अहोरात्रौ इति इतरेतरद्वन्द्वः एव इह उदाहर्तुम् उचितः इत्यत आह अनन्तरत्वादिति तत्र अनन्तरत्वात् इत्यतः आरभ्य अस्माभिः अग्रे समन्वयनं करिष्यते परन्तु अत्र कश्चन व्याख्यात्रा दोषः आचरितः अस्ति तस्य दोषस्य विषये अस्माभिः किञ्चिदत्र विचारः कर्तव्यः वर्तते नाम गतपङ्क्तिः या व्याख्यात्रा उक्ता का न च नपुंसकत्वस्यापि अयम् पुंस्त्वविधिः अपवादः इति वाच्यम् इति यदुक्तं खलु तत्र हेतुः दर्शितः कः पुरस्तादपवादाः अनन्तरान् विधीन् बाधन्ते न तु उत्तरान् इति न्यायेन अस्य पुंस्त्वविधेः परवल्लिङ्गता मात्रापवादत्वात् इति यद् हेतुः प्रदर्श्यमानः वर्तते सः असङ्गतः वर्तते कुतः यतः पुरस्तादपवादाः अनन्तरान् विधीन् बाधन्ते इति यः न्यायः वर्तते सः न्यायः प्रकृते न प्रवर्तते एव कुतः यतः रात्रान्हाः पुंसि इति पुरस्तात् अपवादः नास्ति पश्यन्तु तद् अवधानेन पश्यन्तु सूत्रक्रमः एवमस्ति अस्माभिः सूत्रत्रयमादाय विचारः क्रियमाणः वर्तते सनपुंसकम् इति पर्वल्लिङ्गं द्वन्द्वतत्पुरुषयोः इति रात्रान्हाः पुंसि इति च तत्र कौमुद्याः क्रमे पर्वल्लिङ्गं द्वन्द्वतत्पुरुषयोः इति सूत्रम् आदौ वर्तते रात्रान्हाः पुंसि इति सूत्रम् अनन्तरं वर्तते सनपुंसकम् इति सूत्रं ततः अपि अग्रे वर्तते परन्तु पुरस्तादपवादन्यायस्य प्रवृत्त्यर्थं वयं कौमुद्याः क्रमं न आश्रयामः वयं तु अष्टाध्याय्याः क्रमं पश्यामः अस्तु तर्हि एषु त्रिषु सूत्रेषु अष्टाध्याय्यां किं शास्त्रं पूर्वं किञ्च परं तत्र अस्ति आवश्यकी दृष्टिः अतः तत्रुच्यते तत्र पश्यन्तु किं सनपुंसकम् इति सूत्रं वर्तते सप्तदशम् अर्थात् त्रिषु सूत्रेषु प्रथमे क्रमे सनपुंसकम् इति सूत्रं वर्तते पर्वल्लिङ्गं द्वन्द्वतत्पुरुषयोः इति सूत्रं वर्तते षड्विंशं चतुर्थे पादे षड्विंशम् अतः सनपुंसकानन्तरं क्रमः वर्तते पर्वल्लिङ्गं द्वन्द्वतत्पुरुषयोः इत्यस्य ततः सूत्रं वर्तते रात्रान्हाः पुंसि नवविंशं सूत्रं वर्तते 17th सूत्रं सनपुंसकं 26th सूत्रं पर्वल्लिङ्गं द्वन्द्वतत्पुरुषयोः 29th इति सूत्रं वर्तते रात्रान्हाः पुंसि इति एवं खलु तर्हि कथम् एषः व्याख्याता अत्र पुरस्तादपवादाः इति न्यायम् आदाय पूर्वपक्षम् उपस्थापयति पश्यन्तु किमुक्तं न च नपुंसकत्वस्याप्ययम् पुंस्त्वविधिः अपवादः इति वाच्यम् तत्र कथयति अग्रे किम् पुरस्तादपवादः अनन्तरान् विधीन् बाधन्ते नोत्तरान् भोः
किमुक्तं नपुंसकत्वस्यापि अयं पुंस्त्वविधिः अपवादः नाम सनपुंसकस्य इति विधेः अयं विधिः कः रात्रान्हाः पुंसि इति नास्ति अपवादः कुतः पुरस्तादपवादः अनन्तरान् विधीन् बाधन्ते नोत्तरान् भोः प्रकृते रात्रान्हाः पुंसि इति सूत्रं पुरस्तादेव नास्ति खलु पुरस्तात् तु सनपुंसकम् इति अस्ति खलु ततः अनन्तरविधिः वर्तते पर्वलिङ्गं द्वन्द्वतत्पुरुषयोः ततः उत्तरविधिः वर्तते रात्रान्हाः पुंसि च परन्तु पुरस्तात् अपवादं भवान् कम् अत्र गृह्णन् वर्तते रात्रान्हाः पुंसि इति सूत्रं भवान् पुरस्तात् अपवादं परिगणयन् वर्तते कथं न शक्यते खलु तत्तु सनपुंसकम् इति सूत्रस्य कृते अनन्तरविधिः वर्तते उत्तरविधिः वर्तते अनन्तरविधि सनपुंसकम् इति सूत्राय अनन्तरविधिः वर्तते पर्वलिङ्गम् इति उत्तरविधिः वर्तते रात्रान्हाः पुंसि इति अतः पुरस्तात् अपवादन्यायविषयः सनपुंसकम् इति सूत्रविषये यदि भवता उच्यते तर्हि तु युज्यते परन्तु रात्रान्हाः पुंसि च इति सूत्राय भवान् तत्र पुरस्तात् अपवादन्यायस्य उपस्थितिं कुर्वन्नस्ति तन्न युज्यते भोः यतः पुरतः एव नास्ति अष्टाध्यायीक्रमे पुरतः एव न वर्तते एषः तु अन्ते वर्तते तृतीये स्थले वर्तते एतत् सूत्रत्रिके एतत् सूत्रत्रये रात्रान्हाः पुंसि इति तृतीये स्थले वर्तते एवं खलु अतः एतं विचारमादाय यः पूर्वपक्षः अत्र स्थाप्यमानः वर्तते व्याख्यात्र सः पूर्वपक्षः न युज्यते अतीव अत्र भ्रान्तिः जाता वर्तते इत्येव वक्तव्यम् न च नपुंसकत्वस्याप्ययं पुंस्त्वविधिरपवादः इति वाच्यम् पुरस्तादपवादाः अनन्तरान् विधीन् बाधन्ते नोत्तरान् इति न्यायेन अस्य पुंस्त्वविधेः पर्वलिङ्गता मात्रापवादत्वात् कथं पुंस्त्वविधेः पर्वलिङ्गता मात्रापवादत्वात् अयं पुरतः एव नास्ति तर्हि तस्य न्यायस्य प्रवृत्तिरेव अत्र न वर्तते अतः सर्वात्मना दुष्यति एषा पङ्क्तिः सिद्धान्तविरुद्धा च वर्तते अतः नाम पूर्वपक्षिणः अपि एषा पङ्क्तिः न युज्यते अतः एषा पङ्क्तिः अस्यां पङ्क्तौ कृपया पाठकाः अवधानं न कुर्वन्तु अथवा परिष्कृत्य अत्र प्रकारान्तरेण मूलस्य समन्वयनाय प्रयत्नः कर्तव्यः मूलस्य समन्वयनाय अस्माभिः तु प्रयत्नः अत्र करिष्यते एव परन्तु एतां पङ्क्तिं विहाय एव अग्रे युक्तिं ददाति अग्रे पुनः किमपि कथयति किं तस्माद् अहोरात्रौ इति इतरेतरयोगद्वन्द्वः एव उदाहर्तुम् उचितः नाम अहोरात्रौ इत्यत्र इतरेतरयोगद्वन्द्वः एव वक्तव्यः कस्य प्रवृत्त्या पर्वलिङ्गं द्वन्द्वतत्पुरुषयोः इत्यस्य प्रवृत्त्या परन्तु तन्न भवति एषापि पङ्क्तिः सिद्धान्त नाम पूर्वपक्षः एव यदा सम्यक् नास्ति तदा एषापि पङ्क्तिः प्रकृते समीचीना नास्ति अतः नितान्ततया भ्रान्तिरेव अत्र वर्तते अस्तु भवतु नाम तर्हि अहम् इदानीं प्रकृते व्याख्यातुः एतत् पुरस्तादपवाद इत्यादि पूर्वपक्षे कृताया कल्पना तां कल्पनां परित्यज्य मूले यदुक्तं मूले नाम भट्टोजीदीक्षितग्रन्थे यदुक्तं तत्र उक्तं सिद्धान्तम् आदाय समन्वयनं करोमि तत्रैव समन्वयनं करोमि किमुक्तं तत्र रात्रान्हाः पुंसि च इत्यस्य सूत्रार्थः कृतः एतदन्तौ द्वन्द्वतत्पुरुषौ पुंस्येव इति ततः तत्र सिद्धान्तः उक्तः अनन्तरत्वात् परवल्लिङ्गतापवादोऽप्ययम् परत्वात् समाहारनपुंसकतां बाधते इति पश्यन्तु अस्य अर्थः एवम् अवगन्तव्यः नाम अनन्तरत्वात् नाम रात्रान्हाः पुंसि इति सूत्रं कस्य सूत्रस्य कृते अनन्तरसूत्रं भवति
इति चेत् परवल्लिङ्गं द्वन्द्वतत्पुरुषयोः इति परवल्लिङ्गता विधायकं यत् सूत्रं वर्तते तस्य सूत्रस्य कृते अयं विधिः अनन्तरविधिः भवति। कः विधिः? रात्राह्नाः पुंसि इति। तर्हि कथयति अनन्तरत्वात् परवल्लिङ्गतापवादः अयम्, नाम परवल्लिङ्गतां प्रबाध्य तिष्ठति। कथं? तत्र एका परिभाषा वर्तते। अनन्तरस्य विधिर्वा भवति प्रतिषेधो वा भवति। अनन्तरं विद्यमानं यत् सूत्रं वर्तते तस्य विधिः भवति अथवा प्रतिषेधः भवति इति। तच्च वयं यत्र सा परिभाषा आगमिष्यति तत्रैव पठिष्यामः। तर्हि तत्परिभाषाबलात् प्रकृते अनन्तरं विद्यमानः यः विधिः वर्तते रात्राह्नाः पुंसि इति, तस्य विधेः परवल्लिङ्गं तद्वतत्पुरुषयोः इति विधेः अपवादत्वं भवति। अर्थात् परवल्लिङ्गं द्वन्द्वतत्पुरुषयोः इत्यस्य विधेः अपवादतां भजते रात्राह्नाः पुंसि। अतः एव अहोरात्र इत्यत्र परवल्लिङ्गं द्वन्द्वतत्पुरुषयोः इत्यनेन परवल्लिङ्गत्वं न भवति इत्यर्थः। अपि च किम् उक्तवान्? अपवादोऽप्ययम्, नाम तस्य सकृद्बाधं कृत्वा, कस्य? परवल्लिङ्गं द्वन्द्वतत्पुरुषयोः इत्यस्य अनन्तरविधित्वात् बाधं कृत्वा तत्र का परिभाषा उपतिष्ठते? अनन्तरस्य विधिर्वा भवति प्रतिषेधो वा भवति इति परिभाषा उपतिष्ठते। अतः इति न्यायः उपतिष्ठते। तन्न्यायवशात् प्रकृते परवल्लिङ्गतायाः बाधः रात्राह्नाः पुंसि इत्यनेन भवति। अग्रे उच्यते परत्वात् समाहारनपुंसकतां बाधते। नाम सनपुंसकम् इत्यस्य कृते परशास्त्रं वर्तते। किम्? रात्राह्नाः पुंसि। अतः सनपुंसकम् इत्यनेन सनपुंसकम् इत्यनेन नपुंसकत्वं समाहारत्वात् प्राप्यमाणम् आसीत्। कुत्र? अहोरात्र इत्यत्र। तस्यापि बाधः अनेन सूत्रेण क्रियते। केन? रात्राह्नाः पुंसि इत्यनेन। अस्तु, तर्हि व्याख्यातुः दोषं किञ्चित् चिन्तयन्तु, अत्र विचारणां कुर्वन्तु, अपि च एतावत् विचारितम् अंशं बुद्धौ संस्थाप्य प्रवर्तन्ताम्। एतादृशदोषाविष्करणे मम एव यदि भ्रमः स्यात् यदि, तर्हि अहमपि निर्देष्टव्यः भवद्भिः श्रोतृभिः। अग्रे सूत्रस्यास्य उदाहरणानि अत्र च विद्यमानं वार्तिकम् अस्माभिः अग्रिमपाठे पठिष्यन्ते। अत्रैव तावत् मङ्गलं क्रियते। मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। तिष्ठामः।